गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरये नमः। प्राचेतसस्तु भगवन् अपरोहितक्षः त्वत्सेवनं व्यदितसर्गविवृत्तिकामः आविर्बभूवित तदा लसदष्टबाहुः तस्मै वरं तदितदां च वधूमसिक्नम्। तस्यात्मजाः त्वयुतमीश पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषये समुमोच साभं भक्तोत्तमस्पृशिरन् उग्रहमेव मेने। षष्ट्या तदो दुहितृभिः सृजदकुलौकान् दौहित्रसूनुरत तस्य स विश्वरूपः त्वत्सोत्रवर्मितमजापयतीन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वजैत्रः। प्राक्सूरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसः प्रभावात् लब्ध्वैकपुत्रमद तत्र हदे सपत्नी सङ्घैरमुख्य तव सह तव माययासौ। तं नारदस्तु सममङ्गिरसा दयालुः सम्प्राप्य धावदुपदश्च सुदस्य जीवं कस्यास्मि पुत्र इति तस्य गिरा विमोहं त्वक्त्वाद्वदर्शनविधौ नृपतिं न्ययुङ्क्त। सोऽस्त्रं च मन्द्रमपि नारददोत्तलब्ध्वा दोषाय शेषवपुषो ननुते तपस्यन् विद्याधरादिपतितां सहि सप्तरात्रे लत्वाप्यकुण्डमदिरन्वभजद्भवन्तम्। तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण भक्तनुदिसिद्धगणान्वृतेन प्रादुर्भवन्न चिरतोऽनुदिपिः प्रसन्नः तत्त्वमनुगृह्य तिरोददात्। त्वद्भक्तमौलिरतसोऽपि च लक्षलक्षं वर्षाणि हर्षुलमणा भुवनेषु कामं सङ्गाभयन् गुणगणं तव सुन्दरीभिः सङ्गाधिरेगरगितो ललितं चचार। अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं स्वरूप्य किरिमाप्य महत्समाजे निस्सङ्गमङ्गकृतवल्लभम् अङ्गजारिं तं शङ्करं परिहसन् उमयाभिसेवे। निःसम्प्रमस्त्वयम् अयाचितशापमोक्षो वृत्तासुरत्वम् उपगम्य सुरेन्द्रयोति भक्त्यात्मतत्त्वकथनैः समरे विचित्रं चत्रोरभिब्रह्मपास्य कथः पदं ते। त्वत्सेवनेन तिदिरिन्द्रवधोत्यथापि तान् प्रत्युदेन्द्रसुकृतो मरुतोऽभिलेभे दुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तातृसस्त्वमवमां पवनालयेश। गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरये नमः।